శ్రీ గురుభ్యో నమః. హరి ఓం గణనాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతానः శృण्वन्नोतिभिः सेदसादनं प्रणो देवी सरस्वती वाचेभिर्वाजिनीवते धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्. भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः दृष्टुवागुंसस्तनूभिः दशम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु. ओम शांति शांति शांति. नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं रथं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समस्तात्. त्वं वाङ्मयः चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरों गणाधीं पूर्वमुच्चार्य वर्णाधीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् आरेण रुद्धम् एतत्तव मनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः सैषा गणेशविद्या गणकर्षिः निःश्रुद्गायत्रे छन्दः गणपतिर्देवता. ओं गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्. एकदन्तं चतुर्हस्तं भाषमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलब्धाङ्गं रक्तपुष्पैः सुभोजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च षष्ट्यादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपतये नमो गणपतये नमः प्रमथपतये
नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ओम हर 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 ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंखाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमश्चम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च आर्ष्याय च नमः प्रसरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः षष्प्याय च फेन्याय च नमः शिखत्याय च प्रभाख्याय च ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ओम संच मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे श्रेयश्च मे धृतिश्च मे विश्वं च मे महश्च मे संभिश्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे श्रेयं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुध्वं च मे मित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुधीनं च मे। ओम शांति शांति शांति। श्री गुरुभ्यो नमः। हरिः ओम। स्वस्ति प्रजाभ्यां परिपालयन्त्यां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः सोमस्तु नित्यं। समस्तलोकाः सुखिनो भवन्तु। समस्तलोकाः सुखिनो भवन्तु। समस्तलोकाः सुखिनो भवन्तु। ओम शांति शांति शांति। श्री गुरुभ्यो नमः। हरिः ओम।
भवानी माँ साई भवानी देवी भवानी माँ साई भवानी महेश्वरा शिव महेश्वरा शिव महेश्वरा साई राम शिव महेश्वरा शिव शंकर शिव महादेवा साई राधा महेश्वरा ओम जगदीश्वर हर महादेवा ओम त्रिभुवन पाल बाबा साई देवा ओम त्रिभुवन पाल बाबा साई देवा महादेवा
గోవింద గోకుల నందన గోవింద రామ గోవింద గోకుల నందన గోపాల రామ కృష్ణ గోవింద శ్రీ బృందావన గోపాల రామ కృష్ణ గోవింద శ్రీ బృందావన గోపాల मनोहर गोकुल बाला आई मुरारी गोपी मनोहर गोकुल बाला आई मुरारी गोकुल नंदन गोपाला भूषितांगसाई चंद्रशेखरा रत्नभूषितांगसाई चंद्रशेखरा अलनेत्र शूलधारी साई शंकरा रत्नभूषितांगसाई चंद्रशेखरा
శంభో నటన శేఖరా భక్తివాస సాయి దేవ సాయి శంకరా సాయి శంకరా సాయి శంకరా సాయి శంకరా సాయి శంకరా సత్య సాయి శంకరా సద్భూత సాంగ సాయి చంద్రశేఖరా బాలనేత్ర శూలధారి సాయి శంకరా సద్భూత సాంగ సాయి చంద్రశేఖరా ప్రధాన ప్రియకరా సాయి శంకరా సాయి శంకరా సాయి శంకరా రామపాద ప్రియకరా సాయి శంకరా సాయి శంకరా హర హర శివ శంభో నటన శేఖరా భక్తివాస సాయి దేవ సాయి శంకరా సాయి శంకరా సాయి శంకరా సాయి శంకరా సాయి శంకరా సత్య సాయి శంకరా హర హర శంభో శివ శంభో హర హర శంభో శివ శంభో హర హర శంభో శివ శంభో హర శంభో శివ శంభో హర శంభో శివ శంభో సాయి చంద్రశేఖరా శాంతి శాంతి భవంతు సమస్తలోకా సుఖినో భవంతు సమస్తలోకా సుఖినో భవంతు